मुक्तसङ्गो नहं वादी। मुक्तसङ्गो नहं वादी। धृत्युत्साहसमन्वितः। धृत्युत्साहसमन्वितः। सिद्ध्यसिद्ध्योर्निर्विकारः। सिद्ध्यसिद्ध्योर्निर्विकारः। कर्ता सात्विक उच्यते। कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सुः। रागी कर्मफलप्रेप्सुः। लुब्धो हिंसात्मको शुचिः। लुब्धो हिंसात्मको शुचिः। हर्षशोकान्वितः कर्ता। हर्षशोकान्वितः कर्ता। राजसः परिकीर्तितः। राजसः परिकीर्तितः। अयुक्तः प्राकृतः स्तब्धः। अयुक्तः प्राकृतः स्तब्धः। शठो नैष्कृतिकोलसः। शठो नैष्कृतिकोलसः। विषादी दीर्घसूत्री च। विषादी दीर्घसूत्री च। कर्ता तामस उच्यते। कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव। बुद्धेर्भेदं धृतेश्चैव। गुणतस्त्रिविधं शृणु। गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण। प्रोच्यमानमशेषेण। पृथक्त्वेन धनञ्जय। पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च। प्रवृत्तिं च निवृत्तिं च। कार्याकार्ये भयाभये। कार्याकार्ये भयाभये। बन्धं मोक्षं च या वेत्ति। बन्धं मोक्षं च या वेत्ति। बुद्धिः सा पार्थ सात्विकी। बुद्धिः सा पार्थ सात्विकी। यया धर्ममधर्मं च। यया धर्ममधर्मं च। कार्यं चाकार्यमेव च। कार्यं चाकार्यमेव च। अयथावत् प्रजानाति। अयथावत् प्रजानाति। बुद्धिः सा पार्थ राजसी। बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या। अधर्मं धर्ममिति या। मन्यते तमसा वृता। मन्यते तमसा वृता। सर्वार्थान् विपरीतांश्च। सर्वार्थान् विपरीतांश्च। बुद्धिः सा पार्थ तामसी। बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते। धृत्या यया धारयते। मनः प्राणेन्द्रियक्रियाः। मनः प्राणेन्द्रियक्रियाः। योगेनाव्यभिचारिण्या। योगेनाव्यभिचारिण्या। धृतिः सा पार्थ सात्विकी। धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान्। यया तु धर्मकामार्थान्। धृत्या धारयतेऽर्जुन। धृत्या धारयतेऽर्जुन। प्रसङ्गेन फलाकाङ्क्षी। प्रसङ्गेन फलाकाङ्क्षी। धृतिः सा पार्थ राजसी। धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं। यया स्वप्नं भयं शोकं। विषादं मदमेव च। विषादं मदमेव च। न विमुञ्चति दुर्मेधा। न विमुञ्चति दुर्मेधा। धृतिः सा पार्थ तामसी। धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधं। सुखं त्विदानीं त्रिविधं। शृणु मे भरतर्षभ। शृणु मे भरतर्षभ। अभ्यासात् रमते यत्र। अभ्यासात् रमते यत्र। दुःखान्तं च निगच्छति। दुःखान्तं च निगच्छति। यत्तदग्रे विषमिव। यत्तदग्रे विषमिव। परिणामे मृतोपमम्। परिणामे मृतोपमम्। तत्सुखं सात्विकं प्रोक्तम्। तत्सुखं सात्विकं प्रोक्तम्। आत्मबुद्धिप्रसादजम्। आत्मबुद्धिप्रसादजम्। विषयेन्द्रियसंयोगात्। विषयेन्द्रियसंयोगात्। यत्तदग्रे मृतोपमम्। यत्तदग्रे मृतोपमम्। परिणामे विषमिव। परिणामे विषमिव। तत्सुखं राजसं स्मृतम्। तत्सुखं राजसं स्मृतम्। यदग्रे चानुबन्धे च। यदग्रे चानुबन्धे च। सुखं मोहनमात्मनः। सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थम्। निद्रालस्य प्रमादोत्थम्। तत्तामसमुदाहृतम्। तत्तामसमुदाहृतम्। न तदस्ति पृथिव्यां वा। न तदस्ति पृथिव्यां वा। दिवि देवेषु वा पुनः। दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तम्। सत्त्वं प्रकृतिजैर्मुक्तम्। यदेभिः स्यात् त्रिभिर्गुणैः। यदेभिः स्यात् त्रिभिर्गुणैः। ब्राह्मणक्षत्रियविषाम्। ब्राह्मणक्षत्रियविषाम्। शूद्राणां च परन्तप। शूद्राणां च परन्तप। कर्माणि प्रविभक्तानि। कर्माणि प्रविभक्तानि। स्वभावप्रभवैर्गुणैः। स्वभावप्रभवैर्गुणैः। शमोदमस्तपः शौचम्। शमोदमस्तपः शौचम्। क्षान्तिरार्जवमेव च। क्षान्तिरार्जवमेव च। ज्ञानं विज्ञानमास्तिक्यम्। ज्ञानं विज्ञानमास्तिक्यम्। ब्रह्मकर्म स्वभावजम्। ब्रह्मकर्म स्वभावजम्। शौर्यं तेजोधृतिर्दाक्ष्यम्। शौर्यं तेजोधृतिर्दाक्ष्यम्। युद्धे चाप्यपलायनम्। युद्धे चाप्यपलायनम्। दानमीश्वरभावश्च। दानमीश्वरभावश्च। क्षात्रं कर्म स्वभावजम्। क्षात्रं कर्म स्वभावजम्। कृषिगौरक्ष्यवाणिज्यम्। कृषिगौरक्ष्यवाणिज्यम्। वैश्यकर्म स्वभावजम्। वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म। परिचर्यात्मकं कर्म। शूद्रस्यापि स्वभावजम्। शूद्रस्यापि स्वभावजम्। स्वे स्वे कर्मण्यभिरतः। स्वे स्वे कर्मण्यभिरतः। संसिद्धिं लभते नरः। संसिद्धिं लभते नरः। स्वकर्मनिरतः सिद्धिं। स्वकर्मनिरतः सिद्धिं। यथा विन्दति तच्छृणु। यथा विन्दति तच्छृणु। यतः प्रवृत्तिर्भूतानां। यतः प्रवृत्तिर्भूतानां। येन सर्वमिदं ततम्। येन सर्वमिदं ततम्। स्वकर्मणा तमभ्यर्च्य। स्वकर्मणा तमभ्यर्च्य। सिद्धिं विन्दति मानवः। सिद्धिं विन्दति मानवः। श्रेयान् स्वधर्मो विगुणः। श्रेयान् स्वधर्मो विगुणः। परधर्मात् स्वनुष्ठितात्। परधर्मात् स्वनुष्ठितात्। स्वभावनियतं कर्म। स्वभावनियतं कर्म। कुर्वन्नाप्नोति किल्बिषम्। कुर्वन्नाप्नोति किल्बिषम्। सहजं कर्म कौन्तेय। सहजं कर्म कौन्तेय। सदोषमपि न त्यजेत्। सदोषमपि न त्यजेत्। सर्वारम्भा हि दोषेण। सर्वारम्भा हि दोषेण। धूमेनाग्निरिवावृताः। धूमेनाग्निरिवावृताः। असक्तबुद्धिः सर्वत्र। सर्वत्र। असक्तबुद्धिः सर्वत्र। जितात्मा विगतस्पृहः। जितात्मा विगतस्पृहः। नैष्कर्म्यसिद्धिं परमाम्। नैष्कर्म्यसिद्धिं परमाम्। सन्न्यासेनाधिगच्छति। सन्न्यासेनाधिगच्छति। सिद्धिं प्राप्तो यथा ब्रह्म। सिद्धिं प्राप्तो यथा ब्रह्म। तथाप्नोति निबोध मे। तथाप्नोति निबोध मे। समासेनैव कौन्तेय। समासेनैव कौन्तेय। निष्ठा ज्ञानस्य या परा। निष्ठा ज्ञानस्य।